आवृत्योरधिमध्यं पूर्वस्यां दिशि पुरन्दरश्रीमान् अभ्रमवीटाधिरूढो विभ्रममस्माकमनिशमातनुतात् त्वत्कोणे व्यजनश्रुक्तोमरपात्रसृवन्नशक्तिधरः स्वाहा स्वाधा समेतः सुखयतु मां हव्यवाहनः सुचिरं। दक्षिणदिगन्तराळे दण्डधरो नीलनिरदच्छायः त्रिपुरापादाब्जभक्तिस्थिरयतु मम निखिलमंहासं निकरं। तस्यैव पश्चिमायां दिशि दलितेन्द्रिवरप्रभश्यामः केठासियष्टिधारी केदानपनयतु यातु दानो मे। तस्या उत्तरदेशे धवलाङ्गो विपुलजशवरारूढः पाश्चात्तपाणिपद्मः पाशे विदलयतु पाशजालानि। वन्दे तदुत्तरहरित्कोणे वायुं च मोरुवरवाहं कोरकिततत्त्वबोधान् गोरक्षप्रमुखयोगिनोऽपि मुहुः। तरुणीरीढप्रधानाः तिस्रो वा तस्य तत्र कृतवासाः प्रत्यग्रकापिशयना पानापरिभ्रान्तलोचनः कलये। तल्लोकपूर्वभागे धनदं ध्यायामि शेवधिकुलेशम् अपि मणिभद्रमुख्यान् अम्बाचरणावलम्बिनो यक्षान्। तस्यैव पूर्वसीमनि तवनीयरचितगोपुरे नगरे कात्यायिनी सहायं कलये सीतां शुकण्डचूडालम्। तत्पुरषोडशवर्णस्थलभाजस्तरुणचन्द्रचूडालान् रुद्राध्याये पठितान् रुद्राणि सहचरणान् भजे रुद्रान्।